ॐ मधुवातारतायते ॐ शुक्रमसि ज्योतिरसि तेजोसि देवो वस्सवितोत्पुनात्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः आज्येन स्नापयामि। ॐ मधुवातारतायते ॐ मधुवातारतायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्त्वौषधीः मधुनक्तमुतोषसि मधुमत्प्रार्थिवगुं रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुम् अस्तु सूर्यः माध्वीर्गावो भवन्तु नः मधुना स्नापयामि। ॐ ताः शर्करा भवन्तः शर्करानागुं शर्करत्वं वज्रो वै शर्करा पशून् परिगृह्णाति तस्मास्तेय वज्रसोनोपहरते शर्करोदकेन स्नापयामि। ॐ याः फलिनीर्या अफला पुष्पायाश्च पुष्पिणीः बृहस्पति प्रसूतास्तानो मुञ्चन्त्वगुंहसः। ॐ याः फलिनीर्या अफला पुष्पायाश्च पुष्पिणीः बृहस्पति प्रसूतास्तानो मुञ्चन्त्वगुंहसः। श्रीमत्सुदर्शनस्वामिने नमः। फलोदकस्नानं समर्पयामि। फलोदकस्नानं समर्पयामि।